ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ. ಶ್ರೀರಾಮದೇವರ ಹೆಸರಲ್ಲೇ ಅಸೀಮಿತ ಶಕ್ತಿ ಇದೆ. ಇಂದು ನಾವು ಶ್ರೀರಾಮದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಪಾಪಗಳು ನಾಶವಾಗುತ್ತವೆ, ಆಪತ್ತುಗಳು ಬರುವ ಮೊದಲೇ ನಾಶವಾಗಿ ಹೋಗುತ್ತವೆ. ಮಂತ್ರದಲ್ಲಿ ಇದನ್ನು ಆಪದಾಂ ಅಪಹರ್ತಾರಂ ಎಂದು ಹೇಳಿದ್ದಾರೆ ಮತ್ತು ಸರ್ವ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಆಪದಾಮಪಹರ್ತಾರಂ ದಾತಾರಂ ಸರ್ವ ಸಂಪದಾಂ ಅನ್ನುವುದು ಶ್ರೀರಾಮರಕ್ಷಾ ಸ್ತೋತ್ರದ ಸಾಲು. ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಉತ್ತಮ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ತಲೆಯಲ್ಲಿ ಹೇನು ಸೇರಿದ್ದರೆ ಈ ಒಂದು ಸರಳ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ರಾತ್ರಿ ಮಲಗುವ ಮುನ್ನ ತಲೆಯ ಬುಡಕ್ಕೆ ಕಹಿಬೇವಿನ ಎಣ್ಣೆಯನ್ನು ಹಚ್ಚಿ ಬೆಳಿಗ್ಗೆ ಎದ್ದ ತಕ್ಷಣ ಸ್ನಾನ ಮಾಡಿ. ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಹೇನಿನ ಸಮಸ್ಯೆ ದೂರವಾಗುತ್ತದೆ. ಏಕೆಂದರೆ ಕಹಿಬೇವಿಗೆ ಕ್ರಿಮಿಘ್ನ ಗುಣವಿದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಶ್ರೀರಾಮ ಜಯಂ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಬಂಧುಗಳೇ, ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಓಂ ಶ್ರೀರಾಮಾಯ ನಮಃ. ಆಪದಾಮಪಹರ್ತಾರಂ ದಾತಾರಂ ಸರ್ವಸಂಪದಾಂ. ॐ श्रीरामाय नमः। आपदामपहर्तारं दातारं सर्वसम्पदाम्। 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 ॐ। श्रीरामाय नमः। आपदामपहर्तारं दातारं सर्वसम्पदाम्। ॐ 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 ॐ श्रीरामाय नमः। आपदामपहर्तारं दातारं सर्वसम्पदाम्। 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 ॐ ॐ श्रीरामाय नमः। आपदामपहर्तारं दातारं सर्वसम्पदाम्। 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 ॐ। ॐ श्रीरामाय नमः। आपदामपहर्तारं दातारं सर्वसम्पदाम्। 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 ॐ श्रीरामाय श्रीरामाय नमः। आपदामपहर्तारं दातारं सर्वसम्पदाम्। ॐ श्रीरामाय नमः। आपदामपहर्तारं दातारं सर्वसम्पदाम्।